നമസ്തേ. സമ്പ്രതി വാർത്താः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी. केरळराज्य खादी संघस्य सह अध्यक्षस्थाने पुनरपि CPM केरळराज्य समिति अंगः श्री P जयराज महोदयः नियुक्तः अस्ति. मुख्यकार्यदर्शी उद्योगमन्त्री श्री P राजीव भवति. अतीतवर्षे 60 कोटि रूप्यकाणां वस्त्राणाम् अनुबन्धसामग्रीणां च व्यवहारः कृतः आसीत्. अस्मिन् वर्षे 100 कोटि रूप्यकाणां वस्त्राणि विक्रेतुं एनिक्कुं वेणं खादी मह्यमपि खादीं रोचते इति मुद्रावाक्यद्वारा विपणनं कर्तुं निश्चिताय. भारतीय तैलनिगमेन इंडियन ऑयल कॉर्पोरेशन अधिकृतैः सह धारणां कृत्वा कासरगोड जिल्लायां मावुंगाल, कण्णूर जिल्लायां पापिनिश्शेर्यां च 2 विक्रियशाले आरब्धुमपि खादी बोर्ड संघः निश्चिताय. कोट्टयं वैद्यकीय कलाशालायाः पुरातनमन्दिरं भस्मीभूय डी बिंदु इति युवती मृदा अस्ति. 2 घण्टा समयं तत्रस्थे मंदिर अवशिष्टस्य अधः लग्ना सा मृदा आसीत्. गुरुवारे 11 वादने एव दुरन्तः अजायत. 14तम वार्ड प्रदेशस्थ शौचालय भागः एव पतितः अस्ति. पतितभागे कोऽपि जनः नास्ति इति विश्वासादेव रक्षाप्रवर्तनं मन्दगतिं कृतम् अस्ति. तत्समये 70 रोगिणः तत्रस्थे आसन्. झटित्येव तान् निष्कासयितुम् अधिकृतानां निर्णयं विरुध्य चाण्डी उम्मन् MLA प्रभृतयः रङ्गम् अगच्छन्. धन्यवादः.